अथ श्री राघवेंद्र स्तोत्रम। श्री पूर्णबोधगुरुतीर्थपयब्धिपारा कामारिमाक्ष विषमाक्ष शरस्प्रचन्ति पूर्वोत्तरामिततरङ्गचरुत्सुहंसा देवालिसेवितपराङ्घ्रिपयोजलग्ना जीवेशभेदगुणपूर्ति जगत्सुसत्व नीचोच्चभावमकरक्रकणैः समेता दुर्वाद्यजापति गिलैर्गुरु राघवेन्द्र वाग्देवता सरिदममं विमलीकरोतु। श्रीराघवेन्द्रः सकलप्रदाता सपादकञ्जद्वय भक्तिमद्भ्यः अगाधृसंवेदनदृष्टिवज्रः क्षमा सूरेन्द्रोऽवतु मां सदायम्। श्रीराघवेन्द्रो हरिपादकञ्ज निसेवनाल्लब्धसमस्तसम्पत् देवस्य भावो दिविचद्रुमोऽयम् इष्टप्रदो मे सततं स भूयात्। भव्यस्वरूपो भवदुःखतोल सङ्घाग्निचर्य सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेशो दुरत्ययोपप्लवसिन्धुसेतुः निरस्तदोषो निरवध्यवेशः प्रत्यर्थिमूकत्वनिदानभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निर्जितभव्यशेषः सन्तानसम्पत्परिशुद्धभक्ति विज्ञानवाग्देह सुपाठवादीन् दत्त्वा शरीरोत्तसमस्तदोषान् हत्वासनव्याद्गुरुराघवेन्द्र यत्पादोदकसञ्चयः सुरनदी मुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्गविलसत्प्रख्यातपुण्यावः दुस्तापत्रयनाशिनो भुवि महावन्द्या सुपुत्रप्रदो व्यङ्गस्वङ्गसमृद्धिदोग्रह महापापापहस्तं श्रेये यत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायितमानसाये यत्पादपद्मपरिकीर्तनजीर्णवाचः तद्दर्शनं दुरितकाननदावभूतम् सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमध्वमतवर्धनः विजेन्द्रकराब्जोत्तसुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो यतिराट् गुरुर्मे शाद्भयापः ज्ञानभक्तिसुपुत्रायुर्यशः श्रीपुण्यवर्धनः प्रतिवादी जयस्वान्तभेदचिन्नादरो गुरुः सर्वविद्याप्रवीण्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतश्रीशः समुपेक्षितभावचः अपेक्षितप्रदातान्नो राघवेन्द्रान्न विद्यते दया दाक्षिण्यवैराग्यवाक्पाटवमुखाङ्कितः शापानुग्रहशक्त्योऽन्यो राघवेन्द्रान्न विद्यते अज्ञानविस्मृतिभ्रान्तिसंशयापस्मृतिक्षया तन्द्राकम्पच कौण्टमुखाये चेन्द्रियोद्भावः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः। ॐ श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताद्भावितान् नित्यमिष्टार्थाः शून्यसंशयः हन्तु नः कायजान् दोषान् आत्मात्मीयसमुद्भवान् सर्वानपि पुमर्थांश्च ददातो गुरुरात्मावित् इति कालत्रये नित्यं प्रार्थनां यः करोति सः इहामुत्राप्तसर्वेष्टो मोदतेन्नात्र संशयः अगम्यमहिमा लोके राघवेन्द्रो महायशाः श्रीमध्वमतदुग्धाब्धि चन्द्रोऽवतु सदा नगः सर्वयात्राफलावाप्तये यथाशक्तिप्रदक्षिणं करोमि तव सिद्धस्य वृन्दावनगतं जलं शिरसाधार्याम्यद्य सर्वतीर्थफलाप्तये सर्वाभीष्टार्थसिद्ध्यर्थं नमस्कारं करोम्यहं तव संकीर्तनं वेदशास्त्रार्थज्ञानसिद्धये संसारे क्षेसागरे प्रकृतितगादे सदा दुस्तरे सर्वावद्यजलग्रहैरनुपमैः कामादिभङ्गाकुले नानाविभ्रमदुर्भ्रमे मितभयस्तोमादिघेनोत्कटे दुःखोत्कृष्टविषये समुद्धरगुरो मामग्नरूपं सदा राघवेन्द्रगुरुस्तोत्रं यः पठद्भक्तिपूर्वकं तस्य कुष्ठादिरोगाणां निवृत्तिस्त्वरया भवेत् अन्धोऽपि दिव्यदृष्टिः शादेन मूकोऽपि वाक्पतिः पूर्णायुः पूर्णसम्पत्तिः स्तोत्रस्य जपाद् भवेत् यः पिबेज्जलमेतेन स्तोत्रेणैवाभिमन्त्रितं तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात् यद्वृन्दावनमासाद्य पङ्गुः खञ्जोऽपि वाजनः स्तोत्रेणानेन यः कुर्यात् प्रदक्षिणनमस्कृतिः स जङ्गालो भवेदेव गुरुराजप्रसादतः सोमसूर्योपरागे च पुष्यार्कादि समागमे
योनुत्तममिदं स्तोत्रम् अष्टोत्तरशतं जपेत् भूतप्रेतपिशाचादिपीडा तस्य न जायते। एतत् स्तोत्रं समुच्चार्य गुरोर्वृन्दावनान्तिके दीपसंयोजनात् ज्ञानं पुत्रलाभो भवेद्ध्रुवम्। परवादिजयो दिव्यज्ञानभक्तादिवर्धनं सर्वाभीष्टप्रवृद्धिश्या नात्र कार्यविचारणा। राजचोरमहाव्याघ्रसर्पनक्रादिपीडनं न जायते स्तोत्रस्य प्रभावान्नात्र संशयः। यो भक्त्या गुरुराघवेन्द्रचरणद्वन्द्वं स्मरन् यः पठेत् स्तोत्रं दिव्यमिदं सदा न हि भवेत् तस्यासुखं किञ्चन। किन्त्विष्टार्थसमृद्धिरेव कमलानाथप्रसादोदयात् कीर्तिर्दिग्विदिता विभूतिरतुला साक्षी हयाश्रोत्रिः। इति श्रीराघवेन्द्रार्य गुरुराजप्रसादतः कृतं स्तोत्रमिदं पुण्यं श्रीमद्भिरर्पणाभिदैः। पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे। आपादमौलिपर्यन्तं गुरुणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथः। दुर्वादिद्वान्तरवये वैष्णवेन्दिवरेन्दवे श्रीराघवेन्द्रगुरवे नमो अत्यन्तदयालवे। कोऽपि यत्प्रसादेन मुकुन्दशयनायते राजराजायते रिक्तो राघवेन्द्रतमाश्रये। इति श्रीमदप्पणाचार्यविरचितं श्रीराघवेन्द्रस्तोत्रम्।